पवित्रं जीवनं तथा स्वरूपिण्यै तस्यै देव्यै नमो नमः <laughs> नमः श्रीयतिराजाय विवेकानन्दसूरये स्वामिने तापहारिणे नमः शिवाय शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं गतिस्त्वं परमेश्वर वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देवा सर्वकार्येषु सर्वदा ॐ गणपतये नमः ॐ ऐं शारदा शारदादेव्यै नमः ॐ श्रीरामकृष्णाय नमः ॐ श्रीविवेकानन्दगुरवे नमः ॐ श्रीवेङ्कटेश्वरस्वामिने नमः ॐ श्री, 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 श्री पार्वतीपरमेश्वराय नमः